क्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशके प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशा कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं चतुर्थाध्यायस्य तृतीय पादस्य व्याख्यानं प्रचलति। अद्य पूर्वं तेन प्रोक्तं इति सूत्र विषये व्याख्यानं भवति। तेन प्रोक्तं इति सूत्र विषये काशिकाकारः वदति तेन इति तृतीया समर्थात् प्रोक्तं इत्येतस्मिन् अर्थे यथा विहितं प्रत्ययो भवति। अर्थात तृतीयांतात् यन्ता तावन्तात् प्रातिपदिकाच्च परे प्रोक्तम् इत्यर्थे तत्र प्रत्यय यथा विहिताः प्रत्ययाः यथा विहितं प्रत्ययाः भवन्ति। प्रोक्तम् इत्यस्य किं तात्पर्यम् इति विषये काशिकाकारः व्याख्याति प्रकर्षेण उक्तं प्रोक्तम् न तु कृतं। तत्र प्रोक्तम् इत्यर्थः तत् केवलं तत्र प्रकृष्टेण उच्चारणम् इत्येव भवति तेन कृतम् इत्यर्थः तस्य भवति। यतोहि कृते ग्रन्थे इत्यनेनैव सूत्रेण तस्य तात्पर्यस्य गतत्वात् पृथक्तया तत्र प्रोक्तशब्दस्य कृतम् इत्यर्थः न कर्तुं शक्यते अन्यथा कृते ग्रन्थे इति सूत्रमे व्यर्थं स्यात्। अन्येन कृता माथुरेण प्रोक्ता माथुरो वृत्तिः। यदा केनचित् अन्येन काचन वृत्तिः कृता वर्तते किन्तु माथुरेण सा वृत्तिः प्रोक्ता अतः सा वृत्तिः माथुरी वृत्तिः भवति। एवं पाणिनिना प्रोक्तं पाणिनीयम् अपि शलेन प्रोक्तं अपि शलिना प्रोक्तं अपि शलं काशकृत्स्नेन प्रोक्तं काशकृत्स्नम् एवं रूपेण एतेषां प्रयोगाणां स्थितिः भवति इति व्याख्यातवान् काशिकाकारः। अत्र विषये भाष्यकारः अत्र विचार्यते तेन प्रोक्तं सूते प्रोक्तग्रहणम् अनर्थकं तत्र अदर्शनात् इति वार्तिकं वर्तते। अर्थात् तेन प्रोक्तम् इति सूत्रे प्रोक्तग्रहणम् अनर्थकं वर्तते तत्र प्रयोगेषु प्रोक्तम् इत्यस्य अर्थस्य स्वरूपं लोके नैव दृश्यते इति भाष्यकारस्य पूर्वपक्षः वर्तते। प्रोक्तग्रहणम् अनर्थकं किं कारणं तत्र अदर्शनात् तत्र नाम लोके अदर्शनात्। अत्र प्रोक्तग्रहणम् अनर्थकं तत्र दर्शनात् इति कथनस्य आवश्यकता कथम् अनुभूता शास्त्रकारेण इति तावत् पूर्वं विचारणीयमस्ति। कारणमस्ति प्रपूर्वकः वचधातुः प्रकाशन रूपे अर्थे अध्यापन रूपे अर्थे च वर्तते। कुत्रचित् करण विषये अपि अत्र वर्तते तत्र प्रकाशन रूपे अर्थे तादृश प्रयोगः न दृश्यते। अध्यापन रूपे अर्थे तत्र पूर्वं
तद सह विषय तत्र उक्तः वर्तते। तस्मिन् विषये अध्यापन विषय पूर्व कथितमस्ति। अतः तद्विषयेपि एतन्न वक्तव्यं भवति। पुनः अत्र अतएव अत्र उक्तम् अस्ति द्वितीये तु सूत्रान्तरेण सिद्धम्। अतः तृतीयः यः विषयः वर्तते करणरूपः तस्मिन् विषये अत्र भवति। यतो हि ग्रामे ग्रामे कलापं काठकं च पोच्यते। ग्रामे ग्रामे पाठशालाः एवं रूपेण अत्र वर्तते। एवभूतः कश्चन ग्रामविशेषः नासीत् पूर्वतनकाले यत्र गुरुकुलाः न स्युः। सर्वत्र गुरूणां तत्र तादृशभूताव्यवस्था कृता वर्तते यत्र छात्राः अध्ययनं कुर्वन्ति स्म। अतएव ग्रामे ग्रामे तत्र कलापकशाखायाः अध्यापनं भवति, काठकशाखायाः अध्यापनं भवति। कलापकमधीते काठकमधीते इत्येव तस्य विषये प्रचलति, तत्र व्यवहारः भवति। एवं नास्ति यदा कश्चन सुशर्मा नामकः अध्यापकः वर्तते, सः कामपि शाखाम् अध्यापयति, तर्हि तत्र सुशर्मणा प्रोक्तं सौशर्मणम् एवं रूपेण तादृशव्यवहारः न दृश्यते। सुशर्मणा प्रोक्तं काठकं सौशर्मणं काठकम् एवं प्रयोगः कश्चन स्यात्, किन्तु तादृशप्रयोगः तादृशः न दृश्यते। अतः ग्रामे ग्रामे कालापकं काठकं च प्रोच्यते तत्र अदर्शन, तत्र अर्थात् तस्मिन् तस्मिन् विषये तस्याः शाखा तस्याः सत्याः शाखायाः विषये सौशरणमित्यादिभूतानां प्रयोगाणां तादृशं स्वरूपं नैव दृश्यते इत्यर्थः। अतैव न च तत्र प्रत्ययः, प्रत्ययः दृश्यते अर्थात् तद्विषये एवं भूतः प्रोक्तार्थे कश्चन प्रत्ययः तत्र व्यवहारे न दृश्यते। किन्तु यत्र कुत्रापि दृश्यते तर्हि तत्र किं स्यात्, उच्यते ग्रन्थे च दर्शनं। यत्र च दृश्यते ग्रन्थः सः कृते ग्रन्थे इति सूत्रेणैव तस्य सिद्धिः स्यात्, तेन प्रोक्ते सूत्रस्य आवश्यकतैव नास्ति। कृते ग्रन्थे इत्येव सिद्धम्। अग्रे तावत् उच्यते छन्दोर्थं तर्हि इदं वक्तव्यं, नहि छन्दांसि क्रियन्ते नित्यानि छन्दांसि, तर्हि छन्दोर्थं तर्हि इदं वक्तव्यं, छन्दः विषये तद् वक्तव्यं भवति। नहि छन्दांसि क्रियन्ते इति छन्दसां तत्र छन्दसां तत्र तेषां छन्दसां विषये प्रोक्तम् इत्येव वक्तुं शक्यते, एवं तथा न वक्तुं शक्यते। अतः एतत् आवश्यकमस्ति छन्दोर्थम् इति चेत् तुल्यम् इत्युच्यते। यतो हि छन्दोर्थं तर्हि इदं वक्तव्यं, छन्दः विषये छन्दः प्रोक्तः, छन्दः विषये तत्र प्रोक्तारः तेन प्रोक्तम् इति विषये छन्दः विषये वक्तव्यं। नहि छन्दांसि क्रियन्ते, यतो हि छन्दः छन्दांसि नित्यानि सन्ति, तेषां तत्र करणं न भवितुमर्हति नित्यानि छन्दांसि। तदा उक्ते छन्दोर्थमिति तत्तुल्यं, छन्दोर्थमिति चेत् तुल्यं, छन्दोर्थमिति चेत् तत्तुल्यम् एतद् भवति। ग्रामे ग्रामे काठकं कालापं च प्रोक्षते तत्र अदर्शनात्, तत्र प्रोक्तार्थः न दृश्यते, तत्र प्रत्ययः तादृशः न दृश्यते
न च तत्र प्रत्ययः दृश्यते, अर्थात प्रोक्तार्थे प्रत्ययः कश्चन भूतः न दृश्यते। अग्रे तावत् विचारः भवति ग्रन्थे च दर्शनात्, ग्रन्थार्थे तत्र दृश्यते, यत्र दृश्यते ग्रन्थः सः तत्र कृते ग्रन्थे इत्येव श्रूयते। यत्र ग्रन्थः दृश्यते तस्मिन् विषये तत्र कृते ग्रन्थे इति सूत्रेण एव तत्र प्रत्ययः भवति, एतत्सूत्रं तत्र आवश्यकं न भवति किल। अग्रे तावत् विचारः भवति पुनः, ननु कुशोक्तं नहि छन्दांसि क्रियन्ते नित्यापि छन्दांसि, छन्दांसि नित्यानि भवन्ति, तत्र तादृशः तत्र प्रोक्तविषयः विचारः कः प्रोक्त इत्युक्ते तत्र तेषां करणत्वं सिद्ध्येत, अनित्यत्वं स्यात्, अत्र नित्यानि छन्दांसि भवन्ति इति दोषः वर्तते, नहि छन्दांसि क्रियन्ते नित्यानि छन्दांसि। उच्यते यद्यपि अर्थः नित्यः या तु असौ वारणानुपूर्वी सा अनित्या इति कस्यचित् सिद्धान्तः वर्तते, वास्तविकसिद्धान्तः अयं नास्ति। अतः यद् अत्र उच्यते यद्यपि अर्थः नित्यः, अर्थः नित्यः वर्तते, किन्तु या तु असौ वर्णानुपूर्वी शब्दस्य वर्तते सा अनित्या, यतोहि तत्र कदाचित् भवति कदाचित् न भवति, विषयभेदात् शब्दशक्तेः भेदात् तत्र अनुपूर्वी भिन्ना भवति। अतः उच्यते यद्यपि अर्थो नित्यः या तु असौ वर्णानुपूर्वी सा अनित्या तद्भेदात् चैतद् भिन्नं भवति। काटकं कला अकालापकं पैपलादकम् एवं प्रयोगः भवति, काटकेन प्रोक्तकं काटकं कलापेन प्रोक्तं कलापकेन प्रोक्तं कलापकं मुद्गेन प्रोक्तं मुद्गकं पलादेन प्रोक्तं पैपलादकं। अत्र भूमि प्रत्येते श्रद्धा भवन्ति सिद्धाः, तो काटकं कलापकं मौदं मौदकं पैपलादकं एते प्रयोगाः तद्रूप्या भवन्ति। एतस्मिन् विषये अत्र तद्भेदात् इति प्रतीकमादाय यत् कथयति आनुपूर्विभेदात् इत्यर्थः, तद्भेदात् आनुपूर्विभेदात् तथा कठादयोः वेदानुपूर्व्याः कर्तार एव न तु स्थितायाः एव सुशर्मादियत् प्रोक्तारः, तत्र आनुपूर्विभेदात् तत्र ततश्च कठादयोः वेदानुपूर्व्याः तत्र कर्तार एव तेषां कर्तारः भवन्ति, न तु स्थितायाः सुशर्मादिवत् प्रवृत्तारः, ततश्छन्दांस्यपि कृते ग्रन्थे इत्येव सिद्धः प्रत्ययः इति वदति। अत्र विषये नागेशभट्टस्य भूयान् विचारः, नागेशभट्टः कथयति तुल्यमेतद् इति प्रतीकमादाय अंशेन वेदस्य नित्यत्वं स्वीकृत्य अंशेन अनित्यत्वम् आह, अंशेन वेदस्य नित्यत्वं स्वीक्रियते, यत् यः पाठः वेदानुपूर्वी रूपः सः नित्यः, अंशेन अनित्यत्वम् आह, अतएव अंशेन अनेन वेदस् वेदान अनेन वेदत्वं छन्दो छन्द शब्दार्थो भयवृत्ति इति निरूपितम्। वेदः केवलं शब्दरूपः नास्ति, अर्थरूपोऽपि वर्तते, अतः शब्दार्थो शब्दार्थो भयस्य नित्यत्वम् अत्र सिद्धम्। शब्दार्थो भयवृत्ति यत्र वेदशब्दस्य वर्तते तत्र उच्यते ननु धाता यथा पूर्वमगमकल्पयत, यदा तत्र शब्दार्थो भय इत्यस्य वेदत्वमस्ति, धाता यथा पूर्वमकल्पते इत्यादुश्रुतिबलेन आन्पूर्वीपि आन्पूर्वी अपि सैव वर्तते इति नव्य पूर्वमीमांसा सिद्धान्तः वर्तत्वस्य सिद्धान्तः स आन्पूर्वी अनित्यभूत् अनित्यभूत् इत्युक्तम् अत आह महाप्रलयादिष्वपि इति कथनं वर्तते।
या त्वसौ इति प्रतीकमादा यः कैयटा कतवान् महाप्रलयादिषु वर्णानुपूर्वी विनाशे पुनः उत्पद्य ऋषया संस्कारातिशयाद्वा वेदार्थविशोधशब्दस्तां विदधति अर्थात महाप्रलयादि विषये वर्णानुपूर्वीयः विनाशः भवति पुनः ऋषयः उत्पद्य संस्कारातिशयाद् वेदार्थं स्मृत्वा शब्दरचनां विदधति इति तत्र नव्यानां केषाञ्चित् मीमांसकानां मतं वर्तते। तस्य विषये व्याख्यानं विदधाति नागेशः कानुपूर्व्या तत्क्षण घटितत्वेन अनित्यत्वम्। कानुपूर्व्या तत्क्षण घटितत्वेन उच्चारणसमये तदेव अनित्यत्वम् इति केचित् तन्न यद्यपि अर्थः नित्यः इति वाक्यशेषविरोधात् अर्थस्यापि ज्योतिष्टावदेः अनित्यत्वात् प्रवाह विच्छेदे नित्यत्वम् उभयोरपि विषये भवति। स्मात् मन्वन्तर भेदेन आनुपूर्वी भिन्नैव वेदस्यापि आनुपूर्वी भिन्ना भवति मन्वन्तर भेदः। किन्तु तस्य नित्यत्वं कथं साध्यते प्रवाह विच्छेद न प्रवाह से अविच्छेद प्रवाह कदाचित भी तत्र न अवरुद्ध तो प्रवाह विच्छेद न नित्यत्वं तु उभयोरपि अर्थात शब्दस्य अपि नित्यत्वं आनुपूर्वे अपि नित्यत्वं भवति। तस्मात् मन्वन्तर भेदेन आनुपूर्वी भिन्नैव हनुमन्वन्तरभेदेन वेदस्य वेदानाम् अनुपूर्वी भिन्ना भवति। प्रतिमन्वन्तरं चैषा श्रुतिः अन्या विधीयते इत्येव कुत्रचित् तत्त्वं प्राप्यते। तत्र प्रतिमन्वन्तरम् अर्थात् यदा मन्वन्तरः परिवर्तते तदा श्रुतिः स्वरूपमपि अन्या भवति अनुपूर्वी अन्या भवति केषाञ्चित् मतं वर्तते। नागेशात्र परे तु इत्यादिना वक्ति परे तु अर्थः नित्य इत्यत्र कृतकत्व विरोधि नित्यत्वस्यैव अभ्युपगम कृतकत्व विरोधि नित्यत्व तत्र कृतकत्वं नास्ति। यदा अन्येषां कार्याणां तत्र कृतकत्वं कश्चन कर्ता भवति तादृशं स्वरूपम् एतस्य नास्ति। अर्थो नित्य इत्यत्र कृतकत्व विरोधि नित्यत्वस्यैव कृतकत्व विरोधि कृतकत्वं नास्ति कस्यचित् कर्तृत्वं नास्ति अत एव एतस्य नित्यत्वं तादृशं वर्तते इति वयं स्वीकुर्मः। पूर्वपक्षिणा तादृश नित्यस्यैव छन्दः सूक्तेः पूर्वपक्षिणा यः तत्र एतस्य शब्दस्य विषये अनुपूर्व्याः अनित्यत्वविषये यः स्वीकरोति तस्मिन् विषये उच्यते एवञ्च अर्थशब्देन अत्र ईश्वर अर्थशब्देन सामान्य अर्थः घटपटादयः एव अत्र न गृह्यन्ते तेषाम् अनित्यत्व अर्थः अत्र नित्यः सः अर्थः कीदृशः स ईश्वररूपः एवञ्चार्थ शब्देन अत्र ईश्वरः मुख्यतया तस्यैव अत्र पूर्वपक्षिणा तादृशनित्यस्यैव छन्दः सूक्ते कृतकत्वविरोधनित्यत्वस्यैव पूर्वपक्षिणात् अत्र छन्दः सूक्ते तस्यैव ग्रहणं कृतं वर्तते। एवं रूपेण अत्र अर्थशब्देन अत्र ईश्वरः तत्र स्वीक्रियते कथं मुख्यतया तस्यैव सर्ववेदतात्पर्यविधानात् मुख्यतया सर्ववेदानां तात्पर्यम् ईश्वरः एव भवति। किं प्रमाणम् अत्र ईश्वरः एव मुक्तवेदमुक्तवेद तात्पर्यत्वेन वर्तते। गीतायाम् उक्तमस्ति एतश्च सर्वैरहमेव वेद्यः अनेन
सर्ववेद प्रतिपाद्यत्वं ईश्वरे समागतम्। तत्र वर्णानुपूर्व्याः अनित्यत्व विषये अत्र यः कैयटः कथयति अनुपूर्वी वेदादिकर्ता सकटादेव वेदानुपूर्व्याः कर्तार एव तु न स्थितायाः एव सुवर्णादि सुशर्मादिवत् प्रवक्ता एवं व्यापार एतस्य व्यवहार विषय वर्तते। अग्रे तावत् विचारः भवति न तर्हि इदानीम् इदं वक्तव्यं तर्हि प्रोक्तम् इति इदानीं न वक्तव्यम् इति अर्थः। भाष्यकारः कथयति वक्तव्यं च किमर्थं वक्तव्यम् एतस्य अर्थस्य लाभः तु तत्र भिन्नेनैव सूत्रेणैव जातं किमर्थम् एतत् सूत्रं भवति यत्तेन प्रोक्तं न च तेन कृतं यत्तेन प्रोक्तं किन्तु तेन न कृतं वर्तते यथा प्रयोगस्य दृष्ट्या अत्र माधुरी वृत्तिः वर्तते मधुरेण कृता माधुरी वृत्ति यही तरही अस्य निबंधनमस्ति इदमे वक्तव्य यदि तरही अस्य निबंधनमस्ति तर माधुरी वृत्ति इदमे वक्तव्य तन्न वक्तव्यं भवति कदम उच्यते तदपि अवश्यं वक्तव्य अनेन प्रोक्तं सोपि एवं रूपेण एतस्य प्रयोगम् अत्र दत्तं वर्तते यत्तेन प्रोक्तं न च तेन कृतं यत्तेन प्रोक्तं किन्तु तेन कृतं नास्ति तस्य व्याख्यानवादी वै कृतं वर्तते। अग्रे तावत् उच्यते तदवश्यं वक्तव्यम् अग्रे तावत् विचारः भवति यदि तर्हि निबन्धनमस्ति इदमेव वक्तव्यं तन्न वक्तव्यं तदप उच्यते तदपि अवश्यं वक्तव्यं यत्तेन कृतं न च तेन प्रोक्तं यत्तेन कृतं न च तेन प्रोक्तं तदपि वक्तव्यं यथा वाररुचं काव्यं जालूकाः श्लोकाः अत्र तत्र मधुरेण कृतम् अत्र माधुरेण प्रथमतः प्रकाशितम् इति तस्य माधुरीत्यस्य स्वरूपं भवति एतेन कृतं न च तेन प्रोक्तं वारुचं काव्यं जालूकाः श्लोकाः तेन कृतं तेन प्रोक्तं तेन कृतं न च तेन कृतं प्रोक्तम् इत्यर्थः। अतएव अत्र उच्यते यत्तेन प्रोक्तं न च तेन कृतं प्रोक्तं तु तेन किन्तु तेन कृतं नास्ति तादृशसूत्रे माधुरी वृत्ति यदि तर्हि अस्य निबन्धनमस्ति इदमेव वक्तव्यं तन्न वक्तव्यम् इतर निबन्धनमस्ति तादृशरूपं वर्तते सर्वम् एवं रूपेण अत्र विचारः भवति। अग्रे उच्यते तन्न वक्तव्यम् यतो हि अत्र ये तर्हि अस्य निबन्धनमस्ति इदमेव वक्तव्यं तन्न वक्तव्यम् अर्थात् अत्र विचारः जायते यत् भाष्यकारेण यदुक्तं यदि तर्हि अस्य निबन्धनमस्ति तर्हि इदमेव वक्तव्यं किन्तु यत्र नास्ति तत्र एतन्न वक्तव्यं एकः विचारयति यत् भाष्यकारः कथयति तदपि अवश्यं वक्तव्यं यत्तेन कृतं न च तेन प्रोक्तं तत्रा विषये प्रत्ययः भवति वाररुचं काव्यं जालूकाः श्लोकाः इति रूपेण तत्र आगच्छति। एवं रूपेण एतस्मिन् सूत्रे विचारः अत्र सञ्जातः
अग्रे तावत् सूत्रं वर्तते कलापि वैशा वैशं पायनान्ते वासित्यच। इति सूत्र विषये अत्र प्रतिपादयति काशिकाकारः यत् कलाप्यन्ते वासिनां वैशंपायनान्ते वासिनां च ये वाचकाः शब्दाः तेभ्यः अणिनिः प्रत्ययः भवति तेन प्रोक्तम् इत्येतस्मिन् विषये अणोपवादः छं तु परत्वात् बाधते तत्र कल्पान्ते न कल्पान्ते न वासिनः। अत्र उच्यते कलाप्यन्ते वासिनां वैषम्यं च ये वाचकः शब्दः कलापिनः ये अन्ते वासिनः वैषम्पायनस्य ये अन्ते वासिनः तेषां वाचकः ये शब्दाः तेभ्यः णिनिः प्रत्ययः भवति तेन प्रोक्तम् इत्यस्मिन् अर्थविषये एतत् सूत्रम् अण् प्रत्ययस्य अपवादः भवति छ प्रत्ययं परत्वात् बाधते तत्र कलाप्यन्ते वासिनः अत्र मुख्यतया चत्वारः वर्तन्ते तेषु अत्र तत्र किं भवति उच्यते अणः अपवादः एतत् सूत्रम् अण् प्रत्ययसंवादः ऋणिनि प्रत्ययः तत्र अवादत्वात् अण् प्रत्ययं बाधते तेन प्रोक्तम् इत्यर्थे विहितः अत्र प्रत्ययः छ प्रत्ययं परत्वात् बाधते अतः कलाप्यन्ते वासिनः चत्वारः भवन्ति हरिद्रुः छगली तुम्बरुः तुम्बुरुः उलपः एतेषां चतुर्णाम् अत्र अन्तेवासिनां कथनं कलापिशाखाध्यायिनां वर्तते वैशम्पायनान्ते वाचिनां नवशाखा अत्र कथिताः वर्तन्ते यथा पूर्वम् आचार्य उक्तवासिनः तत्र के अन्तेवासिनः वैशम्पायनस्य वर्तन्ते तत्र उच्यते आलम्बि पलङ्ग कमल एवमेव कमल ऋचाभ अरुणि ताण्ड श्यामायन कठ कलापि अत्र वर्तन्ते अग्रे तावत् एतस्मिन् विषये काशिककारः अत्र तु सम्यक्तया समाधानं ददाति सः कथयति प्रत्यक्षकारिणः गृह्यन्ते न तु व्यवहिताः शिष्यशिष्याः ये प्रत्यक्षाः सन्ति तेषां ग्रहणं भवति ये शिष्यानां शिष्याः तेषां ग्रहणं भवति प्रश्नः भवति कथं कुतः कलापि खण्डायन ग्रहणात् अत्र कलापि इत्यस्य खण्डायन शब्दस्य ग्रहणं वर्तते एतस्मिन् विषये तद्विषये यतोहि अत्र वैशम्पायनस्य ये अन्तेवासिनः सन्ति तेषु आलम्बि पतङ्ग पलङ्ग कमल ऋचाभ अरुणि काण्ड श्मायान श्माये श्माय श्यामायन कठ कलापि एव रूपेण ते दश वर्तन्ते तत्र प्रत्यक्षकारिणः गृह्यन्ते व्यवहितान् गृह्यन्ते यथा पूर्वोक्तं कुतः तत्र कलापि खाण्डायन ग्रहणात् तत्र ही वैशम्पायनान्ते वासी कलापि तदन्ते वासिनः वैशम्पायनादय तेषाम् एवं रूपेण अत्र उक्तं वर्तते तथा ही वैशम्पायनान्ते वासी कलापि तदन्ते वासिनः वैशम्पायने अन्ते वासिनः ये भवन्ति इति कलापि ग्रहणेन
किम कलापि अत्र प्रश्न भवति तथा ही वैशंपायनान्ते वासी कलापि तदन्ते वासिनः वैशंपायनान्ते वासिनः इत्येव भवति अत्र कलाप ग्रहण से पृथक्तया कथं ग्रहणम् अग्रे तावत् उच्यते तथा वैशंपायनान्ते वासी कठः तदन्ते वासी खाडायनः तस्य किम शौनकादिषु पाठेनो तदेतत् प्रत्यक्ष कार्य ग्रहणस्य लिंगमेव रूपेण प्रतिपादितम् अग्रे तावत् उच्यते कलाप्यन्ते वासिनभ्यस्तावत् हरिद्रोणा प्रोक्तम् अधीयते हरिद्राविणः तुम्बुरेण प्रोक्तम् अधीयते तुम्बुरेण उलुप उलुपि पृष्ठे समागता तान् अत्र तस्मिन् विषये अपि अत्र वर्तते हरिद्रोणा प्रोक्तम् अधीयते हरिद्रविणः इति प्रयोगः एवं तुम्बुर इति शब्दः अत्र तुम्बुरेण एवमेव अत्र ऋणि प्रत्यय औलपिनः छगलिनः धेनुकं विषं पायनन्ते एव रूपेण अत्र प्रयोगः कृतः वर्तते अग्रे तावत् कलाप्यन्ते वासिनां ग्रहणम् अत्र वर्तते हरिद्रोणा प्रोक्तम् अधीते हरिद्राविणा तम्बुरणः औलोकनः छगलिनः धेनुकं छगलिनः अत्र धेनुक् प्रत्यय वैशंपायनान्ते वासिभ्यः आलम्बिनः पालङ्गिनः कामाल कामलिनः आर्चा विमन तांडिना श्यामायनिना कठालुकं वक्षति कलापिनश्चाणम् अत्र अणप्रत्यस्ते एवं हरिद्रुरेषा प्रथमस् ततश्चागा छगलितुम्बुरु उलुपेन चतुर्थेन कालापगुणयोचितौ आलम्बश्चिरकः प्राचां पलङ्गकमलाबुभौ ऋचा ऋचभा ऋणिताढ्याश्च मध्यमीयास्त्रयोपरे आत्मनस्तु एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र जातं काशिकादृशा अधुना भाष्यकारदृष्ट्या एतस्य सूत्रविषये वयं प्रचारं कुर्मः कलाभिवैशाना वैशंपायनान्ते वासिभ्यश्च इति विषये अत्र भाष्यकारः कथयति प्रत्यक्षकारिग्रहणम् प्रत्यक्षकारिग्रहणम् अत्र कर्तव्यम् अन्तेवासिभ्यो मा भूत् अन्तेवासी इति शब्दः अन्ते वासुवाचिकी न भवतु एवं रूपेण अत्र विचारः जायते अन्ते कलापन्ते वासिनभ्यस्य प्रत्यक्षकार्यग्रहणं प्रत्यक्षकार्यग्रहणं कर्तव्यम् अन्तेवासिभ्यः मा भूत् एवम् अत्र विचारः जातः भाष्यकारः अत्र पृच्छति तत्तरहि वक्तव्यम् अर्थात् प्रत्यक्षकार्यग्रहणम् अत्र करणीयं वा अन्तेवास्यन्तेवासिभ्यः अत्र वक्तव्यं वा न वा वक्तव्यं प्रत्यक्षकार्यग्रहणम् अत्र करणीयं वा यत् अन्तेवासिभ्यो मा भूत् तत्तरहि वक्तव्यम् उच्यते न वक्तव्यम् तर्हि कथं दोष निगमः स्यात् इत्युच्यते कलापि खाण्डायन ग्रहणं व्यापकं वैशंपायनन्ते वासिषु प्रत्यक्षकारि ग्रहणस्य एतद्विषये उच्यते भाष्यकारेण यदयं कलापि खाण्डायन ग्रहणं करोति तद आचार्यः ज्ञापयति यत् अन्तेवासिभ्यः आचार्यो
तत्र उच्यते यदयम कलापि खंडान ग्रहणं करो तद्यापित आचार्यः अन्ते वास्यन्ते वासिभ्यः न भवति अन्ते वासी अन्ते वासिभ्यः न भवति कथं कृत्वा ज्ञापकं वैसंपायनन्ते वासी कठः कठान्ते वासी खंडायनः वैसंपायनन्ते वासी एवं रूपेण अत्र विचारः अत्र भवति अर्थात अत्र अन्तेवासी स्यात् कलापि खंडायन ग्रहणम् अनर्थकम् स्यात् पश्यतु आचार्यः यत् न अन्तेवासीभ्यः भवति ततः कलापि खंडायन ग्रहणम् अत्र चरितार्थम् एवम् अग्रे पुच्यते छन्दो ग्रहणम् चेत् अदर्था ह्यति प्रसङ्गः छन्दो ग्रहणम् च कर्तव्यम् अन्यथा इतरथा अति प्रसंग अतिव्याप्ति स्यात् इतरथा ही अति प्रसंग स्यात् कथम अति प्रसंग स्यात् इत्युक्ते इहा प्रसज्ये चित्रणा प्रोक्तम् तदा उच्यते श्लोकाः अपि प्रोक्ताः एवं अत्र विषये विचारः सञ्जातः अग्रे तावद् विचारौ अत्र अपरं सूत्रं वर्तते तत्सूत्रं किमस्ति अत्र पुराणप्रोक्तेषु ब्राह्मणकल्पेषु इति सूत्रं वर्तते पुराणप्रोक्तेषु ब्राह्मणकल्पे सूत्रविषये अत्र काशिकाकारः वदति यत् प्रत्ययार्थ विशेषणमेतत् पुराण प्रोक्तेषु ब्राह्मण कल्पेषु इति सूत्रे प्रत्यार्थ विशेषणमेतत् वर्तते तृतीया समर्थात् तृतीयान्तात् प्रोक्तम् इत्यर्थे अणिनिः प्रत्ययः भवति यत् प्रोक्तम् तत् पुराण प्रोक्तः ब्राह्मण कल्पाः ते भवन्तु इति पुराणशब्दात्र पुराणे चिरंतन मुनिना प्रोक्तं मुनि मुनेः ग्रहणं भवति पुराणेन चिरंतनेन मुनिना प्रोक्ताः पुराणप्रोक्ता ब्राह्मणेषु तावत् अत्र उच्यते भाल्लविनः इति प्रयोगः शाक्यायन अर्थात् तत्र भाल्लव तत्र भल्लु कश्चन ऋषिः शाक्यायन ऋषिः ते तत्र इणि प्रत्ययुक्त भाल्लविनः शाक्यानि ऐतरेयिणः इत्यभवत् कल्पेषु तत्र सङ्गी एवं रूपेण अत्र अग्रे विचारः भवति कल्पेषु पैङ्गीकल्पः इति अत्र प्रयोगः भवति तत्रापि इणि प्रत्ययः आरुणपराजि अत्र अरुण पराज इति शब्दाणि प्रत्ययः अग्रे तावत् पुराणप्रोक्त इति विषये तत्र प्रयोजनं पृच्छति पुराणप्रोक्तेषु इति किं याज्ञवल्कानि ब्राह्मणानि अत्र पुराणप्रोक्तत्वं नास्ति इति कृत्वा अत्र न भवतीणि प्रत्ययः आश्मरथः कल्पः याज्ञवल्कादयोः अचिरकालाः इत्याख्यानेषु वार्ता तया व्यवहरति सुप्रकारः तद्विषयता कस्मान् न भवति प्रतिपितं ब्राह्मणेषु यः प्रत्ययः तस्य तद्विषयता विधीयते विनेः अतः याज्ञवल्कशब्दस्य काणादशीपाठात् तत्र अणप्रत्ययः भवति अत्र णिनिप्रत्ययः न भवति न वा अयं योगः छन्दोऽधिकारम् अनुवर्तयति अयं योगः एतत् सूत्रम् छन्दोऽधिकारं न अनुवर्तयति तेन कल्पेष्वपि न भवति पुराणे इति तु निपातनात् अत्र तुडागमः जायते न वा अत्यन्तवादैव तेन पुरातनम् इत्यपि अत्र कथितं वर्तते एवम् एतस्य सूत्रस्य व्याख्यानं काशिकाग्रन्थे समायातं भाष्यकारः अत्र अधिकं न विचारयति केवलम् एतदेव विचारयति यत् पुराणप्रोक्तेषु ब्राह्मणकल्पेषु इति विषये
तत्र याज्ञवल्क्यादीनां प्रतिषेधः वक्तव्यः एतेषां प्रतिग्रहणं न भवति। पुराणप्रोक्तेषु इत्यत्र याज्ञवल्क्यादिभ्यः प्रतिषेधः अत्र वक्तव्यः। याज्ञवल्क्यानि ब्राह्मणानि सौलभानि ब्राह्मणानि इति भूतात्प्रयोगः न भवन्ति इत्येव अत्र मुख्यतया विचारः वर्तते। तत्र कारणं किं कारणम् इति विषये प्रश्नः, तत्र तस्य कारणस्य विषये अत्र उच्यते। तुल्यकालत्वात् समानकालकत्वं तेषां वर्तते, एतान्यपि तुल्यकालानि कालानि एतानि अपि अत्र सौरभ्यभिश्च तत्र एतानि कालं वर्तते। एवमेव एवं भूतः विचारः अत्र भाष्ये समागतः। अग्रे तावत् सूत्रं वर्तते कृते ग्रन्थे, यस्य विषये पूर्वं चर्चा आसीत्। कृते ग्रन्थे इति सूत्रविषये कैयटः काशिकाकारः कथयति यत् अत्रापि कृते ग्रन्थे इत्येन प्रोक्तम् इत्यस्मात् तेन इत्यस्य अत्र अनुवृत्तिर्भवति। तेन तृतीयान्तात् यन्तात् प्रातिद्यन्तात् आवन्तात् प्रातिदिकात् कृते इत्यर्थे यथा विहितं प्रत्ययो भवति। यत्तत् कृतं सः ग्रन्थश्चेत् यथा बरुचिना कृता वाररुचा श्लोकाः अत्र अणप्रत्ययः जातः। एवं हेकुपादेन कृतः ग्रन्थः हैकुपादः ग्रन्थः, भिकुटराटेन कृतः ग्रन्थः वैकुराटः ग्रन्थः, जलुकेन कृतः ग्रन्थः जालुक सर्वत्र अणप्रत्ययः। एवं रूपेण अग्रे विचारः भवति। तत्र ग्रन्थे इति किम्? तत्र ग्रन्थः न भवति, तत्र किञ्चित् अन्यत् भवति। यथा तक्षकृतः प्रासादः, तक्षेन कृतः तक्षकृतः प्रासादः, अत्र न भवति। अत्र कृतम् इत्यस्य किं तात्पर्यम्? उच्यते उत्पादितं कृतं, यत्किमपि उत्पादितं तत् कृतं भवति। विद्यमानमेव ज्ञातम् उपज्ञातं भवति, विद्यमानमेव ज्ञातम् उपज्ञातं भवति इति अयम् अनयोः अत्र विशेषः वर्तते। उपज्ञातशब्दस्य कः अर्थः, कृतशब्दस्य कः अर्थः इति विषये अत्र चिन्तनं जातम्। भाष्यकारः अत्र कृते ग्रन्थे इति सूत्रविषये विचारयति। सः कथयति कृते ग्रन्थे मक्षकादिभ्यो अण, कृते ग्रन्थे इत्यत्र मक्षकादिभ्यो अण प्रत्ययः वक्तव्यः। मक्षिकाभिकृतं माक्षिकम् इति वक्तव्यः। तद्विशेषेभ्यश्च अण वक्तव्यः। सर्गाभिकृतं सारघम्, एवं ग्रिमुतेन कृतं गार्भूतम्, उत्तिकेन कृतं पौत्तिकम्, एवम् अपि वक्तव्यः इति अत्र प्रश्न समाधानं भवति। तर्हि विशेषतया एतत् सर्वं वक्तव्यं वा? स तर्हि वक्तव्यः उच्यते, न वक्तव्यः। तर्हि कथम् एतस्य ग्रहणं स्यात्, कथम् एतेषां सिद्धिः स्यात् इति प्रश्नः उदेति। तद्विषये अत्र भाष्यकारः समादधाति योगविभागात् सिद्धं, योगात् अत्र एतत् सर्वं सिद्धं वर्तते। कृते ग्रन्थ इत्यत्र इति वर्तते, अनत् अग्रे तावत् संज्ञायाम् इति योगः भवति। कृते ग्रन्थे ततः संज्ञायां, संज्ञायां च तेन कृत इत्यर्थे यथा विहितं प्रत्ययः भवति। सर्गाभिकृतं सारगं, ग्रिमुतेन कृत्यं गारमुतम्, उत्तिकेन कृतं पौक्तिकम्, एवं रूपेण तत्र स्वरूपम् आगतम् इति योगविभागस्य अत्र एतादृशं फलं वर्तते। ततः कुलालादिभ्यो भूय, कुलालादिगणे पठतेभ्यः अत्र भूय प्रत्ययः भवति कथं संज्ञायामेव। एवं रूपेण एतत् सूत्रे विषयेपि अत्र विचारः सञ्जातः, अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।